श्रीगुरुभ्यो नमः। विष्णुसहस्रनाम पारायणम् अस्माकं सककुटुम्बानां सपन्तु वर्गानां सर्वेषां क्षेमस्थैर्यधैर्यवीर्य विजयायुः आरोग्य ऐश्वर्याणाम् अभिवृद्ध्यर्थं लोकक्षेमार्थं सकलाभीष्टफलसिद्ध्यर्थं श्री विष्णु सहस्रनाम पारायणं करिष्ये. சென்னை என்ற நகரில் வசிக்கும் உஷாராணி ஆகிய நான் ஸ்ரீ விஷ்ணு சகஸ்ரநாமத்தை வரும் எதிர்கால சந்ததியினரிடம் முன்னெடுத்துக் கொண்டு சேர்ப்பேன் என்று உறுதியளிக்கிறேன். இறைவனை வணங்கி விட்டுத்தான் எந்த வேலையையும் துவங்குவேன். தாய், தந்தை மற்றும் ஆசான் இவர்களை தெய்வத்திற்கு ஒப்பாக கருதுவேன். பெரியோர் சொல் கேட்பேன். பெண்களை தாயாக மதிப்பேன். மனதையும் உடலையும் சுற்றுச்சூழலையும் தூய்மையாக வைத்துக் கொள்வேன். எனது தேசம், தெய்வம், தர்மம் மூன்றும் ஒன்றின் வடிவமே என்று துதிப்பேன். எந்த நிலையிலும் என் குடும்ப பாரம்பரிய சமுதாய மரபை கைவிட மாட்டேன். இந்த உறுதிமொழிகளுடன் இன்றைய பாராயணத்தை துவங்குகிறேன். பரம்பொருளே, என்னை வழிநடத்திச் செல்ல பிரார்த்திக்கிறேன். सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोस्तुते. नमस्तेऽस्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रगदाहस्ते महालक्ष्मी नमोस्तुते. नमस्ते गरुडारूढे कोलासुरभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोस्तुते. सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वपापहरे देवी महालक्ष्मी नमोस्तुते. सिद्धिबुद्धिप्रदे देवी बुद्धिमुक्तिप्रदायिनी मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोस्तुते. आद्यन्तरहिते देवी आदिशक्ति महेश्वरी योगजे योग संभूते महालक्ष्मी नमोस्तुते. स्थूल सूक्ष्म महारौद्रे महाशक्ति महोदरे महापापहरे देवी महालक्ष्मी नमोस्तुते. पद्मासनस्थिते देवी परब्रह्मस्वरूपे परमेशी जगन्माता महालक्ष्मी नमोस्तुते. श्वेतांबरधरे देवी नानालंकारभूषिते जगस्थिते जगन्माता महालक्ष्मी नमोस्तुते. महालक्ष्मी अष्टकं स्तोत्रं यत्पठेत् भक्तिमान् नरः सर्वसिद्धिमवाप्नोति राज्यं प्राप्नोति सर्वदा. एककाले पठेन् नित्यं महापापविनाशनम् त्रिकालं यः पठेन् नित्यं धनधान्यसमन्वितः. त्रिकालं यः पठेन् नित्यं महाशत्रुविनाशनम्. महालक्ष्मी भवेन् नित्यं प्रसन्ना वरदा सुभा इति महालक्ष्मी अष्टकं सम्पूर्णम्. Yes, ma'am. ॐ श्री विष्णु सहस्रनाम स्तोत्रम् शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये. नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्. व्यासं वसिष्ठनप्तारं शक्तेः पौत्रमकल्मषं पराशरात्मजं वन्दे
शुकतातं तपोनिधिं व्यासाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे श्रीवैशम्पायन उवाच श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवम् पुनरेवाभ्यभाषत श्रीयुधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कमर्चन्तं प्राप्नुयुर्वा न वा शुभम् को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसार बन्धनात् श्रीभीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोत्थितः त्वमेव चार्चयन्नित्यम् भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन्नमस्वच्च यजमानस्तमेव च अनादिनिधनं विष्णु सर्वलोकमहेश्वरं लोकाध्यक्षं स्वनित्यं सर्वदुःखोदिहो भवेत् ब्रह्मण्यं सर्वतज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यत्त्वत्या पुण्डरीकाक्षं स्वैरचन्द्रः सदा परमाम्यो महत्तेजः परमाम्यो महत्तपः परमाम्यो महद्ब्रह्म परमाम्यपरायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवदं देवदानां च भूतानां यो व्यवस्थिता ततः सर्वाणि भूतानि भवन्त्यादि युगागमे यस्मिन् च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः छन्दोनुष्टुप् तथा देवो भगवान् देवकीसुतः अमृतां शुद्ध्वो बीजं शक्तिर्देवकीनन्दनः त्रिसामा तृतीयं तस्य सान्ध्यत्वे विमुच्यते विष्णुं विष्णुं महाविष्णुं तपविष्णुं महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम् अस्य श्री विष्णुर्दिव्यसहस्रनामस्तोत्र महामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतांशोद्भवो भानुरिति बीजं देवकीनन्दनस्रष्टेति शक्तिः उद्भवः क्षोभनो देव इति परमो मन्त्रः शङ्खबृन्नन्दकी चक्रीति कीलकं शार्ङ्गधन्वा गदाधर इति अस्त्रं रथाङ्गपाणिरक्षोभ्य इति नेत्रं त्रिसामासामगः सामेति कवचम् आनन्दं परब्रह्मेति योनिः ऋतुः सुदर्शनः काल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानं श्रीमहाविष्णुप्रीत्यर्थे सहस्रनामजपे विनियोगः ध्यानं
क्षीरोदन्वत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानां मालाङ्क्लिप्तासनस्थः स्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्दीनः पुनीयादरिनलिनगदा शङ्खपाणिर्मुकुन्दः भूः पादौ यस्य नाभिर्वियदसुरनिलश्चन्द्रसूर्यौ च नेत्रे कर्णावाशा शिरोद्यौर्मुखमपि दहनो यस्य वास्तेयमब्धिः अन्तस्थं यस्य विश्वं सुरनरखग गोभोगि गन्धर्वदैत्यैः चित्रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि। ॐ नमो भगवते वासुदेवाय। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृद्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्खं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथं। नमः समस्तभूतानाम् आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे शशङ्खचक्रं चक्रीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्याममायताक्षमलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मणी सत्यभामाभ्यां सहितं कृष्णमाश्रये। ॐ नमो भगवते वासुदेवाय। ॐ विश्वत्मै नमः। ॐ विश्वं विष्णुर्वषत्कारो भूतभव्यभवत् प्रभुः भूतगृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञो क्षेत्र एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वशिवस्ताणुर्भूतादिर्निधिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभुः शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो दाता विदादादादुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्रष्टा सविष्टः सविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोकिताक्षप्रदर्दनः प्रबुधस्त्रिद गुप्तामः पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठश्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेता प्रजाभवः अहः संवत्सरो व्याळः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिसृतः वसुर्वसुमना सत्यः समात्मा संहितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः
रुद्रो भगुशिरा बभ्रुर्विश्वयोनिषु शिश्रवाः अमृतः शाश्वतस्थाणुर्वरारोहो महातपाः सर्वकः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्व्यूगश्चतुर्दंशश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशु अमोघ शुचिरुजितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मतुः अतीन्द्रियो महामायो महात्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महात्युतिः अनिर्देशवभुः श्रीमान् अमेयात्मा महात्रिदृक् महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदां पतिः मरीचिर्दमनो हंसः सुवर्णो भुजगोत्तमः हिरण्यनाभः सुतपा पद्मनाभः प्रजापतिः अमृतः सर्वदृक्सिंहः अमृत्युः सर्वदृक्सिंहः सन्दाता सन्तिमान् स्थिरः अजो दुर्मर्शनः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धामः सत्यः सत्यः पराक्रमः निमिषो निमिषस्रक्वी वासस्पतिरुतारदीः अक्रणीर्क्रामणि श्रीमान् न्यायो नेता समीरणः सहस्रमूर्ता विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संप्रवर्धनः अगः संवर्तको वह्निरनिलो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वभुक् विभुः सत्कर्ता सत्कृतिः साधुर्जग्नुर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टः शिष्टकृत्युसिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषाही वृषभो विष्णुर्वृषभर्वा वृषोदरः वर्तनो वर्तमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुतो वसुः नैगरूपो बृहद्रूपः श्रीविष्टप्रकाशनः ओजस्तेजोतिदितरः प्रकाशात्मा प्रतापनः रुद्रस्पष्टाक्षरो मन्त्रः सन्त्रांशुर्भास्करत्युतिः अमृतांशुद्भवो भानुः ससबिन्दुः सुरेश्वरः औषधं जगदस्येदुः सत्यधर्मपराक्रमः भूतभव्य भवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदप्रभुः युगादिकृत्युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्दजित् इष्टो विशिष्टशिष्टेष्टः शिखण्डी नकुशो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रतितः प्राणः प्राणदो वासवानुजः अभानिधिरधिष्ठानम् अप्रमत्तः प्रतिष्ठितः स्कन्दः स्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानु आदिदेवः पुरन्तरः अशोकस्तारणस्तारः शूरः शौरिजनेश्वरः अनुकूलशतावर्तः बत्मी बत्मनिवेक्षणः बत्मनाभोरविन्दाक्षः बत्मगर्भशरीरभृत् महत्तिरुद्धो वृद्धात्मा महोक्षो गरुडध्वजः अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विश्वरोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवानमिताशनः उद्भवक्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गगनो गुगः व्यवसायो व्यवस्थानः संस्थानस्थानधो ध्रुवः परतिः परमस्पष्टः दुष्टः पुष्टः शुभेक्षणः।
रामो विरामो विरदो मार्गो नेयो नयोनयः वीरः शक्तिमदां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदो प्रणवपृदुः हिरण्यगर्भो शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋदुसुतः सनकालः परमेष्टि परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावनस्थानु प्रमाणं बीजमव्ययम् अर्थो नत्तो महाकोशो महाभोगो महाधनः अनिर्विण्णस्तविष्ठो भूर् धर्मयुभो महामहः नक्षत्र नेमि नक्षत्रे क्षमः क्षमः समीहनः यज्ञ इज्जोमगि यज्ञ कृतः सत्रं सताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुहृदः सुमुखः सूक्ष्मः सुकोशः सुकृत मनोहरो जितक्रोधो वीरबाहो वितारणः स्वापनस्व वशो व्यापी नैकात्मा नैककर्मकृत् वस्तलो वस्तलो वस्ति रत्नकर्भक्तनीश्वरः धर्मगुरुधर्मी सदसक्षरमक्षरम् अविज्ञाता सहस्रांशूर्विधाता कृतलक्षणः अवर्तिनीः सत्त्वस्तत्सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्य पुरातनः शरीरभूतभृद्भोक्ता कवीन्द्रो भूरि दक्षिणः सोमपो मृतपः सोमः पुरुजित्पुरुषत्तमः विनयो जयः सत्यसन्धो दासार्हस्सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्बो निधिनिरन्तात्मा महोदतिशयोऽन्तकः अजो महार्हः स्वाभाव्यो जितामित्रप्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मत्रविक्रमः महर्षि कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदास्वाङ्कोजितः कृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो भगवान् भगः नन्दीवनमादिहलायुधः आदित्योदिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वा सर्वदृग्व्यासो वाचस्पतिरयो निजः निर्वाणं भेषजं विशक् सन्न्यासकृत्समः शान्तो निष्ठा शान्तिपरायणं सुपाङ्गः शान्तिदस्सष्टा कुमुदः कुवलेश इषयः गौहितो गोपतिर्गोप्ता विषभाक्षो विषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवर्षवक्षात् श्रीवासः श्रीपतिः श्रीमताम्बरः श्रीधर्षेशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमाल्लोकत्रयाश्रयः स्वच्छस्वङ्गशतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्चिन्न संशयः उदीर्णः सर्वदक्षशूरणीश शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोघः शोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरतप्रद्युम्नो मितविक्रमः कालनेमिनिः वीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः कामी कान्तकृतागमः अनिर्देशवपुर्विष्णुर्वीरो नन्दो धनञ्जयः ब्रह्मण्यो
ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मण्यो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णः पूरयितः पुण्यः पुण्यकीर्तिरणामयः मनोजवस्थितकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुमनाहविः सत्कतिः सत्कतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासस्य वामुनः पूता वासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पतो दृप्तो दुर्धरोता पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिश्चदाननः एको नैकः स वक्तः किं यत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो वक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्कः शन्तनागदी वीरः विषमः शून्यो कृताशीलश्चलच्चलः अमानीमानतो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधामेतजो धन्यः सत्यमेधाधराधरः तेजो वृषो धुतिधरः सर्वशस्त्रप्रक्राम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशिङ्गो गतात्कजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिगा शुभाङ्गो लोकसारङ्कस्तुतन्तुस्तन्तु वर्तनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः शलरि उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्गो वाजसनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाह्रदो महाकर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनोऽनिलः अमृतांशो मृतवपुः सर्वज्ञ सर्वदोमुखः सुलभः सुहृदः सिद्धः शत्रुचिच्छत्रुतापनः न्यक्रोधोदुम्बरो स्वस्थः क्षाणोरान्ध्रनिषूदनः सहस्रार्चिस्तप्तजिह्वः सप्तैधा सप्तवाहनः अमूर्तिरनकोचिन्त्यो भयकृद्भयनाशनः अणोर्बृहत् स्थूलो गुणप्रतिर्गुणो महान् अधृतस्वधृतस्वस्य प्राक्वं शोभं सवर्धनः पाराभृतः कथितो योगी योगी सर्वकामदः आश्रमश्रमणः क्षाम सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्त्रा नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्होर्हः प्रियकृत्प्रीतिवर्धनः विहाय सह निर्ज्योतिर्सुरुचिर्हुतभुक् विभुः रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तदो हि हुतभुक् भोक्ता सुखदो नैकदोग्रजः अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः सना सनातनः समः कपिलः कपिरव्ययः स्वस्तिदः स्वस्तिकृ स्वस्ति स्वस्तिबुक् स्वस्ति दक्षिणः आरोग्र कुंडली चक्र विक्रमूर्जित शासनः शब्दादिगत शब्द सह
शशीरश्वरीकरः अक्रूरपेशनो दक्षो दक्षिणाक्षमिनाम्बरः विद्युत्त्वमो वीतभयपुण्यश्रवणकीर्तनः उत्थरानो दुष्कृतिः पुण्यो दुष्स्वप्रनाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीजितमन्युभयावः चतुरशो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भुवो लक्ष्मी शिविरो रुचिराङ्गदः जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनियोधात पुष्पहास प्रजागरः उद्भगसदपदाचार प्राणद प्राणवप्पनः प्रमाणं प्राणनिलय प्राणभूत्प्राणजीवनः तत्त्वं तत्त्वविदेकात्म जन्मं युक्तो जरादिरः भूर्भुवस्सुरुस्थान सविता प्रपितामह यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञकृद्यज्ञकृद्यज्ञी यज्ञसाधनः यज्ञान्तकृत्यज्ञगुह्यमन्नमन्नादयेव च आत्मयोनि स्वयं जातो वैकानः सामगायनः देवकीनन्दनश्चक्षितीशपापनाशनः शङ्खबृन्नन्दकी चक्री सारङ्गदन्वा गदाधरः तदाङ्गपाणिरक्षोभ्यः सर्वप्रहनायुधः श्री सर्वप्रहनायुध ॐ नमेति वनमानी गदेशाङ्गी शङ्की चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवो विरक्षितुः वनमाली गदेशाङ्गी शङ्की चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवो विरक्षितुः वनमाली गदेशाङ्गी शङ्की चक्री च नन्दकी श्रीमान्नारायण विष्णु वासुदेव विरक्षितुः श्री वासुदेव विरक्षितुः ॐ नमेति इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानामशेषेण प्रकीर्तितं यैदं शृणुयान् नित्यं यश्चाभिपरिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुद्रेकच्छमानवः वेदान्तगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धश्चात् शूद्रः सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्म मद्धार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रचार्थी चाप्नुयात् प्रजां भक्तिमान् यस्तदोध्याय शुचिस्तद्गदमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं न्यादिभ्रातान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमं न भयं क्वचिदाप्नोति वीर्यं तेजस्य विन्दति भवत्यरोगोद्युतिमान् बलरूपगुणान्वितः रोगातो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान् मुच्येत भीतस्तु मुच्येतापन्न आपदः दुर्गान् यतित रत्याशु पुरुषः पुरुषोत्तमं तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मध्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा यादि ब्रह्म सनातनं न वासुदेव भक्तानामशुभं विद्यते क्वचित् जन्म मृत्युजरा व्याधि भयं नैवोपजायते इमं स्तव मदीयान श्रद्धा भक्ति समन्वितः यज्ञो युज्येतात्मसुखं शान्ति क्षीधृति स्मृति कीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो नाशुभास्मतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे दौ स चन्द्रार्क नक्षत्रा खङ्दिशो भूर्महोदधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः ससुरासुर गन्धर्वं सयक्षो राक्षसं जगद्विषे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजो बलं धृतिः वासुदेवात्मकन्याहु क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानमाचार प्रतपं परिकल्पते आचार प्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देव महाभूतानि
धातवः जङ्गमच्छेदं जङ्गन्नारायणो भवम् योगो ज्ञानं तथा सांख्यं विद्या शिल्पादिकर्म च वेदा शास्त्राणि विज्ञानमेतत् सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथक् भूतान्यनेकशः त्रिलोकान्यव्याप्य भूतात्मा भुङ्क्ते विश्वभुङ्व्ययः इमं स्तवं भगवतो विष्णुर्व्यासेन कीर्तितं पठेत् इच्छेत् पुरुषः श्रेयः प्राप्नु सुखानि च विश्वेश्वरमजं देवं जगत्प्रभुमव्ययं भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम् न ते यान्ति पराभव ॐ नम इति अर्जुन उवाच पद्मपत्रविशालाक्ष पद्मनाभसुरोत्तम भक्तानामनुरक्तानां त्राता भव जनार्दन श्रीभगवानुवाच यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव न संशयः ॐ नम इति व्यास उवाच वासनाद् वासुदेवस्य वासितं भुवनत्रयं सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते श्रीवासुदेव नमोऽस्तु ॐ नम इति पार्वत्युवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकं पठ्यते पण्डितैर्नित्यं श्रोतुमिच्छाम्यहं प्रभो ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने श्रीराम नाम वरानन ॐ नम इति ब्रह्मोवाच नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः सहस्रकोटियुगधारिण नम ॐ नम इति संजय उवाच यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवानीतिर्मतिर्मम श्रीभगवानुवाच अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे आर्ता विषण्णाः शिथिलाश्च भीताः घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायण शब्दमात्रं विमुक्तदुःखा सुखिनो भवन्तु आर्ता विषण्णाः शिथिलाश्च भीताः घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायण शब्दमात्रं विमुक्तदुःखा सुखिनो भवन्तु कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि इति श्री विष्णु सहस्रनाम स्तोत्र संपूर्णं यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व परमेश्वर अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष जनार्दन ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः हरि